ओम गुरवे नमः। नमो नमः। नागपुरस्य स्वामीभक्तेन श्री विश्वनाथ दामोदर वराड पांडे महोदयेन मराठीभाषायां लिखितं श्री स्वामी समर्थ महाराजस्य तारक मंत्रं संस्कृते अनुवादितं कृत्वा अधुना अहं वदामि। निःशङ्कं भव निर्भयं भव मनोरे, प्रचण्डं स्वामिबलं साहाय्यकृतरे, अतर्क्यम् अवधूतम् इदं स्मर्तुगामि, अशक्यम् अपि शक्यं करिष्यति स्वामी। यत्र स्वामिपदं तत्र न्यूनं किम्, स्वयं भक्तप्रारब्धं रचयति मातेयम्। आज्ञां विना कालः न नेष्यति तम्, परलोकेऽपि नास्ति भयं तम्। वृथा बिभेसि भयमिदं दूरीभवतु, समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु। जगति जन्म मृत्योः अस्ति खेलं यस्य, मा बिभेहि त्वमसि बालस्तस्य। नूनं भव जागरितः श्रद्धया सहितं, कथं भविष्यसि तां विना स्वामी भक्तस्त्वं। वद तेनैव दत्तः हस्तः कतिवारम्, मा विचल स्वामी दास्यति संगम। विभूति नमन नाम ध्यानादीनि तीर्थम्, स्वामी एव पंच प्राणामृतेऽस्मिन्। तीर्थमिदं गृहाण स्मररे अनुभूतिम्, न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। निःशङ्कं भव निर्भयं भव मनोरे, प्रचण्डं स्वामिबलं साहाय्यकृतरे, अतर्क्यम् अवधूतम् इदं स्मर्तुगामि, अशक्यम् अपि शक्यं करिष्यति स्वामी। यत्र स्वामिपदं तत्र न्यूनं किम्, स्वयं भक्तप्रारब्धं रचयति मातेयम्। आज्ञां विना कालः न नेष्यति तम्, परलोकेऽपि नास्ति भयं तम्। वृथा बिभेसि भयमिदं दूरीभवतु, समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु। जगति जन्म मृत्योः अस्ति खेलं यस्य, मा बिभेहि त्वमसि बालस्तस्य। नूनं भव जागरितः श्रद्धया सहितं
कथं भविष्यसि तां विना स्वामी भक्तस्त्वं। वद तेनैव दत्तः हस्तः कतिवारं। मा विचल स्वामी दास्यति सङ्गम्। विभूति नमन नाम ध्यानादीनि तीर्थम्। स्वामी एव पञ्चप्राणामृतेऽस्मिन्। तीर्थमिदं गृहाण स्मररे अनुभूतिम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। निःशङ्कं भव निर्भयं भव मनोरे। प्रचण्डं स्वामी बलं साहाय्यकृतरे। अतर्क्यम् अवधूतम् इदं स्मर्तुगामी। अशक्यम् अपि शक्यं करिष्यति स्वामी। यत्र स्वामी पदं तत्र न्यूनं किम्। स्वयं भक्तप्रारब्धं रचयति मातेयम्। आज्ञां विना कालः न नेष्यति तम्। परलोकेऽपि नास्ति भयं तम्। वृथा बिभेसि भयमिदं दूरीभवतु। समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु। जगति जन्म मृत्यवोः अस्ति खेलं यस्य। मा भिवेहि त्वमसि बालस्तस्य। नूनं भव जागरितः श्रद्धया सहितं। कथं भविष्यसि तां विना स्वामी भक्तस्त्वं। वद तेनैव दत्तः हस्तः कतिवारं। मा विचल स्वामी दास्यति सङ्गम्। विभूति नमन नाम ध्यानादीनि तीर्थम्। स्वामी एव पञ्चप्राणामृतेऽस्मिन्। तीर्थमिदं गृहाण स्मररे अनुभूतिम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। निःशङ्कं भव निर्भयं भव मनोरे। प्रचण्डं स्वामी बलं साहाय्यकृतरे। अतर्क्यम् अवधूतम् इदं स्मर्तुगामी। अशक्यम् अपि शक्यं करिष्यति स्वामी। यत्र स्वामी पदं तत्र न्यूनं किम्। स्वयं भक्तप्रारब्धं रचयति मातेयम्। आज्ञां विना कालः न नेष्यति तम्। परलोकेऽपि नास्ति भयं तम्।
वृथा बिभेसि भयमिदं दूरीभवतु समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु जगति जन्म मृत्योः अस्ति खेलं यस्य मा बिभेहि त्वमसि बालस्तस्य नूनं भव जागरितः श्रद्धया सहितं कथं भविष्यसि तां विना स्वामी भक्तस्त्वं वद तेनैव दत्तः हस्तः कतिवारं मा विचल स्वामी दास्यति संगम् विभूति नमन नाम ध्यानादीनि तीर्थम् स्वामी एव पञ्चप्राणामृतेऽस्मिन् तीर्थमिदं गृहाण स्मररे अनुभूतिम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् निःशङ्कं भव निर्भयं भव मनोरे प्रचण्डं स्वामी बलं साहाय्यकृतरे अतर्क्यम् अवधूतम् इदं स्मर्तुगामी अशक्यम् अपि शक्यं करिष्यति स्वामी यत्र स्वामी पदं तत्र न्यूनं किम् स्वयं भक्तप्रारब्धं रचयति मातेयम् आज्ञां विना कालः न नेष्यति तम् परलोकेऽपि नास्ति भयं तम् वृथा बिभेसि भयमिदं दूरीभवतु समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु जगति जन्म मृत्योः अस्ति खेलं यस्य मा बिभेहि त्वमसि बालस्तस्य नूनं भव जागरितः श्रद्धया सहितं कथं भविष्यसि तां विना स्वामी भक्तस्त्वं वद तेनैव दत्तः हस्तः कतिवारं मा विचल स्वामी दास्यति संगम् विभूति नमन नाम ध्यानादीनि तीर्थम् स्वामी एव पञ्चप्राणामृतेऽस्मिन् तीर्थमिदं गृहाण स्मररे अनुभूतिम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् निःशङ्कं भव निर्भयं भव मनोरे प्रचण्डं स्वामी बलं साहाय्यकृतरे अतर्क्यम् अवधूतं
इदं स्मर्तुगामी अशक्यम् अपि शक्यं करिष्यति स्वामी यत्र स्वामी पदं तत्र न्यूनं किम् स्वयं भक्तप्रारब्धं रचयति मातेयम् आज्ञां विना कालः न नेष्यति तम् परलोकेऽपि नास्ति भयं तम् वृथा बिभेषि भयमिदं दूरीभवतु समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु जगति जन्म मृत्यवोः अस्ति खेलं यस्य मा भिवेहि त्वमसि बालस्तस्य नूनं भव जागरितः श्रद्धया सहितं कथं भविष्यसि तां विना स्वामी भक्तस्त्वं वद तेनैव दत्तः हस्तः कतिवारं मा विचल स्वामी दास्यति सङ्गम् विभूति नमन नाम ध्यानादीनि तीर्थम् स्वामी एव पञ्चप्राणामृतेऽस्मिन् तीर्थमिदं गृहाण स्मररे अनुभूतिम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम् निःशङ्कं भव निर्भयं भव मनोरे प्रचण्डं स्वामी बलं साहाय्यकृतरे अतर्क्यम् अवधूतम् इदं स्मर्तुगामी अशक्यम् अपि शक्यं करिष्यति स्वामी यत्र स्वामी पदं तत्र न्यूनं किम् स्वयं भक्तप्रारब्धं रचयति मातेयम् आज्ञां विना कालः न नेष्यति तम् परलोकेऽपि नास्ति भयं तम् वृथा बिभेषि भयमिदं दूरीभवतु समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु जगति जन्म मृत्यवोः अस्ति खेलं यस्य मा भिवेहि त्वमसि बालस्तस्य नूनं भव जागरितः श्रद्धया सहितं कथं भविष्यसि तां विना स्वामी भक्तस्त्वं वद तेनैव दत्तः हस्तः कतिवारं मा विचल स्वामी दास्यति सङ्गम् विभूति नमन नाम ध्यानादीनि तीर्थम् स्वामी एव पञ्चप्राणामृतेऽस्मिन् तीर्थमिदं गृहाण स्मररे अनुभूतिम्
न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। निःशङ्कं भव निर्भयं भव मनोरे प्रचण्डं स्वामी बलं साहाय्यकृतरे। अतर्क्यम् अवधूतम् इदं स्मर्तुगामी अशक्यम् अपि शक्यं करिष्यति स्वामी। यत्र स्वामी पदं तत्र न्यूनं किम्। स्वयं भक्तप्रारब्धं रचयति मातेयम्। आज्ञां विना कालः न नेष्यति तम्। परलोकेऽपि नास्ति भयं तम्। वृथा बिभेषि भयमिदं दूरीभवतु। समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु। जगति जन्म मृत्यवोः अस्ति खेलं यस्य। मा बिभेहि त्वमसि बालस्तस्य। नूनं भव जागरितः श्रद्धया सहितं। कथं भविष्यसि तां विना स्वामी भक्तस्त्वं। वद तेनैव दत्तः हस्तः कतिवारम्। मा विचल स्वामी दास्यति सङ्गम्। विभूति नमन नाम ध्यानादीनि तीर्थम्। स्वामी एव पञ्चप्राणामृतेऽस्मिन्। तीर्थमिदं गृहाण स्मररे अनुभूतिम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। निःशङ्कं भव निर्भयं भव मनोरे प्रचण्डं स्वामी बलं साहाय्यकृतरे। अतर्क्यम् अवधूतम् इदं स्मर्तुगामी अशक्यम् अपि शक्यं करिष्यति स्वामी। यत्र स्वामी पदं तत्र न्यूनं किम्। स्वयं भक्तप्रारब्धं रचयति मातेयम्। आज्ञां विना कालः न नेष्यति तम्। परलोकेऽपि नास्ति भयं तम्। वृथा बिभेषि भयमिदं दूरीभवतु। समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु। जगति जन्म मृत्यवोः अस्ति खेलं यस्य। मा बिभेहि त्वमसि बालस्तस्य। नूनं भव जागरितः श्रद्धया सहितं। कथं भविष्यसि
तां विना स्वामी भक्तस्त्वं। वद तेनैव दत्तः हस्तः कतिवारं। मा विचल स्वामी दास्यति सङ्गम्। विभूति नमन नाम ध्यानादीनि तीर्थम्। स्वामी एव पञ्चप्राणामृतेऽस्मिन्। तीर्थमिदं गृहाण स्मररे अनुभूतिम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। निःशङ्कं भव निर्भयं भव मनोरे। प्रचण्डं स्वामी बलं साहाय्यकृतरे। अतर्क्यम् अवधूतम् इदं स्मर्तुगामी। अशक्यम् अपि शक्यं करिष्यति स्वामी। यत्र स्वामी पदं तत्र न्यूनं किम्। स्वयं भक्तप्रारब्धं रचयति मातेयम्। आज्ञां विना कालः न नेष्यति तम्। परलोकेऽपि नास्ति भयं तम्। वृथा बिभेसि भयमिदं दूरीभवतु। समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु। जगति जन्म मृत्योः अस्ति खेलं यस्य। मा भिवेहि त्वमसि बालस्तस्य। नूनं भव जागरितः श्रद्धया सहितं। कथं भविष्यसि तां विना स्वामी भक्तस्त्वं। वद तेनैव दत्तः हस्तः कतिवारं। मा विचल स्वामी दास्यति सङ्गम्। विभूति नमन नाम ध्यानादीनि तीर्थम्। स्वामी एव पञ्चप्राणामृतेऽस्मिन्। तीर्थमिदं गृहाण स्मररे अनुभूतिम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। निःशङ्कं भव निर्भयं भव मनोरे। प्रचण्डं स्वामी बलं साहाय्यकृतरे। अतर्क्यम् अवधूतम् इदं स्मर्तुगामी। अशक्यम् अपि शक्यं करिष्यति स्वामी। यत्र स्वामी पदं तत्र न्यूनं किम्। स्वयं भक्तप्रारब्धं रचयति मातेयम्। आज्ञां विना कालः न नेष्यति तम्। परलोकेऽपि नास्ति भयं तम्।
वृथा बिभेसि भयमिदं दूरीभवतु। समीपे तिष्ठन्तीं स्वामी शक्तिं वेत्तु। जगति जन्म मृत्योः अस्ति खेलं यस्य माभिवेहि त्वमसि बालस्तस्य। नूनं भव जागरितः श्रद्धया सहितं कथं भविष्यसि तां विना स्वामी भक्तस्त्वं। वद तेनैव दत्तः हस्तः कतिवारं मा विचल स्वामी दास्यति संगम्। विभूति नमन नाम ध्यानादीनि तीर्थम् स्वामी एव पञ्चप्राणामृतेऽस्मिन्। तीर्थमिदं गृहाण स्मररे अनुभूतिम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्। न मुञ्चति कदापि स्वामी यस्मै ददाति हस्तम्।